अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः
अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः
उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः
वज्रदंष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादंष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः
हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः
सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म
अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्रीनृसिंह अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। अथ नृसिंह अष्टोत्तरशतनाम स्तोत्रम्। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजश्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलश्चक्री विजयो जयवर्धनः पञ्चाननः परब्रह्म अघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्ष्य प्रतापनः महादष्ट्रायुधः प्राज्ञश्चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुडभद्रो महाभद्रो बलभद्रो सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्त्रकः शिशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भूतो भव्यो विष्णुश्च पुरुषोत्तमः अमोघास्त्रो नखात्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदष्ट्रो वज्रनखो महानादः परन्तपः सर्वमन्त्रैकरूपैश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः
वैशाखशुक्लसम्भूतः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत परमात्मा परञ्ज्योतिर्निर्गुणश्च नृकेसरी परतत्त्वं परन्धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इति श्री नृसिंह अष्टोत्तर शतनाम स्तोत्रम संपूर्णम। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।